मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। इदानीम् अग्रिमम् अभ्यासं कुर्मः। एतद्विषये वयम् अग्रिमम् अभ्यासं कुर्मः। आवरणस्थेषु त्रिषु रूपेषु शुद्धं रूपं रिक्तस्थाने लिखन्तु। यथा नागराजः हिमालयं पश्यिष्यति, पश्यति, द्रक्ष्यति। नागराजः हिमालयं द्रक्ष्यति। पतितः शिशुः रुदिष्यति, रोदिष्यति, रोत्स्यति। पतितः शिशुः रोदिष्यति। कविः काव्यं लिखिष्यति, लिखिष्यति, लेखिष्यति। कविः काव्यं लेखिष्यति। वयं चायं पास्यामः, पिबिष्यामः, पिबास्यामः। वयं चायं पास्यामः। अहं हिन्दीभाषां ज्ञास्यामि, जानिष्यामि, ज्ञास्यामि। अहं हिन्दीभाषां ज्ञास्यामि। भगिनी नूतनवस्त्रं क्रीणीष्यति, क्रेष्यति, क्रीष्यति। भगिनी नूतनवस्त्रं क्रेष्यति। भवान् स्यूतं ददातु। अहं ग्रहीष्यामि, ग्रहीष्यामि, गृह्णीष्यामि। भवान् स्यूतं ददातु। अहं ग्रहीष्यामि। सः प्रवासकाले यानपेटिकां नेष्यति, नयिष्यति, नश्यति। सः प्रवासकाले यानपेटिकां नेष्यति। अहं बान्धवान् आह्वयिष्यामि, आह्वास्यामि, आह्वास्यामि। अहं बान्धवान् आह्वास्यामि। ते सर्वं कार्यं कर्तुं शक्नुष्यन्ति, शक्निष्यन्ति, शक्ष्यन्ति। ते सर्वं कार्यं कर्तुं शक्ष्यन्ति। वयं परश्वः अत्रैव मेलिष्यामः, मिलिष्यामः, मिल्ष्यामः। वयं परश्वः अत्रैव मेलिष्यामः। दृट् लकारविषये अग्रिमम् अभ्यासं कुर्मः। अत्र एकं कोष्ठकम् अस्ति। कोष्ठके केचन शब्दाः सन्ति। ते च अहं, सः, श्वः, परश्वः, प्रपरश्वः, आगामिसप्ताहे, आगामिमासे, आगामिवर्षे। पुस्तकं, पत्रिकां। पठिष्यति, लेखिष्यामि, क्रेष्यति। कोष्ठके स्थितानाम् एतेषां शब्दानां साहाय्येन 30 वाक्यानि रचयन्तु इति सूचना अस्ति। वयम् अभ्यासार्थं कानिचिदेव वाक्यानि रचयामः। यथा अहं श्वः पुस्तकं लेखिष्यामि। सः परश्वः पत्रिकां पठिष्यति। सः आगामिवर्षे पुस्तकं क्रेष्यति। अनेन प्रकारेण अन्यानि अपि वाक्यानि लेखनीयानि। इदानीं वयम् अग्रिमम् अभ्यासं कुर्मः। मोहनः स्वभाविजीवनस्य योजनाम् एवं कर्तुम् इच्छति। तद्विषये सः किं किं चिन्तयति इति वदन्तु। उदाहरणं स्नातकोत्तरपदवीप्राप्तिः। अहं प्रथमं
स्नातकोत्तरपदवीं प्राप्स्यामि विद्यालयत्यागः तदा अहं विद्यालयं त्यक्ष्यामि उद्योगप्राप्तिः अहम् उद्योगं प्राप्स्यामि कन्यापरिणयः अहं कन्यां परिणेष्यामि निवेशनक्रयणम् अहं निवेशनं क्रेष्यामि गृहनिर्माणम् अहं गृहं निर्मास्यामि गृहप्रवेशः अहं गृहं प्रवेक्ष्यामि विदेशगमनम् अहं विदेशं गमिष्यामि ततः प्रत्यागमनम् अहं ततः प्रत्यागमिष्यामि उद्योगत्यागः अहम् उद्योगं त्यक्ष्यामि निर्वाचने भागग्रहणम् अहं निर्वाचने भागं ग्रहीष्यामि मुख्यमन्त्रित्वस्वीकरणम् अहं मुख्यमन्त्रित्वं स्वीकरिष्यामि जनसमस्यापरिहारः अहं जनसमस्यां परिहरिष्यामि अग्रिमः अभ्यासः पूर्वस्थितेषु वाक्येषु सर्वत्र अहम् इति स्थाने मोहनः इति शब्दं योजयित्वा वाक्यानि पुनर्वदन्तु यथा मोहनः प्रथमं स्नातकोत्तरपदवीं प्राप्स्यति तदा सः विद्यालयं त्यक्ष्यति मोहनः उद्योगं प्राप्स्यति मोहनः कन्यां परिणेष्यति मोहनः निवेशनं क्रेष्यति मोहनः गृहं निर्मास्यति मोहनः गृहं प्रवेक्ष्यति मोहनः विदेशं गमिष्यति मोहनः ततः प्रत्यागमिष्यति मोहनः उद्योगं त्यक्ष्यति मोहनः निर्वाचने भागं ग्रहीष्यति मोहनः मुख्यमन्त्रित्वं स्वीकरिष्यति मोहनः जनसमस्यां परिहरिष्यति भविष्यत्काले लृट् लकारस्य अभ्यासं वयं कुर्वन्तः आस्म पूर्वतने पाठे इदानीं तद्विषये एव अग्रिमम् अभ्यासं करिष्यामः एते गृहसदस्याः इदानीं प्रवासार्थं प्रस्थिताः सन्ति तेषां सम्भाषणं पठन्तु वयं सायङ्काले कन्याकुमारीं प्राप्स्यामः प्रथमं समुद्रतीरं गत्वा सूर्यास्तं द्रक्ष्यामः अनन्तरं देवालयं गमिष्यामः तत्र देव्याः दर्शनं करिष्यामः वयं कुत्र निवत्स्यामः देवालयसमीपे प्रवासीमन्दिरम् अस्ति तत्र निवत्स्यामः भोजनव्यवस्था कथम् तत्र अनेके भोजनालयाः सन्ति तत्र गमिष्यामः अथवा प्रथमम् एव खाद्यानि क्रेष्यामः तानि प्रवासीमन्दिरं नेष्यामः तत्र खादिष्यामः रात्रौ तत्रैव स्थित्वा प्रातः प्रत्यागमिष्यामः मित्राणि वयं सम्भाषणं श्रुतवन्तः इदानीम् अग्रिमम् अभ्यासं कुर्मः भवान् एव गृहप्रमुखः सन् गृहसदस्यान् उद्दिश्य एकां प्रवासयोजनां वदतु यथा वयं प्रातः 6 वादने गृहतः प्रस्थानं करिष्यामः वयं 8 वादने उडुपिनगरं प्राप्स्यामः 9 वादने देवदर्शनं करिष्यामः
एतेन क्रमेण अन्यानि अपि वाक्यानि वक्तव्यानि। अग्रिमः अभ्यासः। आवरणे विद्यमानस्य शब्दस्य साहाय्येन एतेषां वाक्यानां परिवर्तनं कुर्वन्तु। यथा गतभानुवासरे सः चलनचित्रं न दृष्टवान्। आगामिभानुवासरे। आगामिभानुवासरे सः चलनचित्रं द्रक्ष्यति। अग्रे ह्यः सा आपणं गतवती। श्वः अपि। श्वः अपि सा आपणं गमिष्यति। जनवरी मासे सः वाराणसीं गतवान्। एप्रिल् कोल्काता। एप्रिल् मासे सः कोल्कातां गमिष्यति। गतमासे सः वस्त्रं क्रीतवान्। आगामिमासे पादरक्षा। आगामिमासे सः पादरक्षां क्रेष्यति। दिनेशः अद्य एकं पत्रं लिखितवान्। श्वः अपि। दिनेशः श्वः अपि एकं पत्रं लेखिष्यति। एतस्यां क्रीडायां वयं जयं प्राप्तवन्तः। अन्यक्रीडा। अन्यक्रीडायाम् अपि वयं जयं प्राप्स्यामः। इदानीं ते विन्ध्यपर्वतं दृष्टवन्तः। इतः परं हिमालयः। इतः परं ते हिमालयं द्रक्ष्यन्ति। ते किञ्चित् धनं दत्तवन्तः। अनन्तरम् अधिकं धनं। ते अनन्तरम् अधिकं धनं दास्यन्ति। ते प्रातःकाले अल्पमेव खादितवन्तः। रात्रौ अधिकं। ते रात्रौ अधिकं खादिष्यन्ति। सा एकस्मिन् चित्रे अभिनीतवती। इतः परं 3 चित्रेषु। सा इतः परं 3 चित्रेषु अभिनेष्यति। सः स्कूटर् यानं चालितवान्। अग्रे कार्यानं। सः अग्रे कार्यानं चालयिष्यति। अग्रिमः अभ्यासः। एतेषां प्रश्नानाम् उत्तरं वदन्तु। यथा भवान् नगरं गमिष्यति वा? आम्, अहं नगरं गमिष्यामि। अग्रे भवान् भवती श्वः पुस्तकं क्रेष्यति वा? आम्, अहं श्वः पुस्तकं क्रेष्यामि। भवान् भवती सायङ्काले नाटकं द्रक्ष्यति वा? आम्, अहं सायङ्काले नाटकं द्रक्ष्यामि। भवान् भवती हिन्दुस्तानीसङ्गीतं श्रोष्यति वा? आम्, अहं हिन्दुस्तानीसङ्गीतं श्रोष्यामि। भवान् भवती प्रश्नं प्रक्ष्यति वा? आम्, अहं प्रश्नं प्रक्ष्यामि। भवान् भवती निश्चयेन सूचयिष्यति वा? आम्, अहं निश्चयेन सूचयिष्यामि। भवान् भवती प्रवासार्थम् अनुजम् अपि नेष्यति वा? आम्, अहं प्रवासार्थम् अनुजम् अपि नेष्यामि। भवान् भवती हैदराबादनगरे मित्रस्य गृहे निवत्स्यति वा? आम्, अहं हैदराबादनगरे मित्रस्य गृहे निवत्स्यामि। भवान् भवती सर्वाणि वस्तूनि आनेष्यति वा? आम्,
अहं सर्वाणि वस्तूनि आनेष्यामि. भवान् भवती उद्योगं त्यक्ष्यति वा? न, अहम् उद्योगं न त्यक्ष्यामि. भवान् भवती साहाय्यं करिष्यति वा? आम्, अहं साहाय्यं करिष्यामि. अग्रिमः अभ्यासः एषः अस्ति. एतेषाम् उत्तराणां प्रश्नवाक्यानि वदन्तु. यथा आम्, अहं परश्वः देहलीं गमिष्यामि. एतदस्ति उत्तरम्. अस्य प्रश्नः भवति, भवान् परश्वः देहलीं गमिष्यति वा? अग्रे आम्, अहं मासाभ्यन्तरे 100 पुस्तकानि विक्रेतुं शक्ष्यामि. भवान् भवती मासाभ्यन्तरे 100 पुस्तकानि विक्रेतुं शक्ष्यति वा? न, अहम् अद्य नूतनं वस्त्रं न क्रेष्यामि. भवान् भवती अद्य नूतनं वस्त्रं क्रेष्यति वा? आम्, वयं श्वः चलनचित्रं द्रक्ष्यामः. भवन्तः भवत्यः श्वः चलनचित्रं द्रक्ष्यन्ति वा? न, अहं न रोदिष्यामि. भवान् भवती रोदिष्यति वा? आम्, वयं पानकं पास्यामः. भवन्तः भवत्यः पानकं पास्यन्ति वा? आम्, अहं सर्वाणि मित्राणि आह्वास्यामि. भवान् भवती सर्वाणि मित्राणि आह्वास्यति वा? न, सर्वाणि वस्तूनि वयमेव न ग्रहीष्यामः. भवन्तः भवत्यः एव सर्वाणि वस्तूनि ग्रहीष्यन्ति वा? आम्, समग्रं व्ययं वयमेव दास्यामः. भवन्तः भवत्यः समग्रं व्ययं दास्यन्ति वा? आम्, अहम् अत्र एव स्थास्यामि. भवान् भवती अत्र एव स्थास्यति वा? न, अहं तद्विषये न चिन्तयिष्यामि. भवान् भवती तद्विषये चिन्तयिष्यति वा? अग्रिमः अभ्यासः. एतानि वाक्यानि पठित्वा आवरणे विद्यमानस्य शब्दस्य साहाय्येन उचितम् उत्तरं वदन्तु. यथा कृपया आगच्छतु, श्वः. अस्तु, अहं श्वः आगमिष्यामि. अग्रे भवान् भोजनं करोतु, अनन्तरम्. अस्तु, अहम् अनन्तरं भोजनं करिष्यामि. भवती पत्रं लिखतु, परश्वः. अस्तु, अहं परश्वः पत्रं लेखिष्यामि. भवान् कृपया मा चिन्तयतु, इतः परम्. अस्तु, अहम् इतः परं न चिन्तयिष्यामि. भवती धनं प्रेषयतु, शीघ्रमेव. अस्तु, अहं शीघ्रमेव धनं प्रेषयिष्यामि. भवान् विषयं सूचयतु. अस्तु, अहं श्वः विषयं सूचयिष्यामि. भवती निश्चिन्ता भवतु, इतः परम्. अस्तु, अहम् इतः परं निश्चिन्ता भविष्यामि. भवान् शुल्कं ददातु, मध्याह्ने. अस्तु, अहं मध्याह्ने शुल्कं दास्यामि. भवती पुस्तकं प्रेषयतु, सायङ्काले. अस्तु, अहं सायङ्काले पुस्तकं प्रेषयिष्यामि. भवान् अवश्यं नाटकं पश्यतु, भानुवासरे. अस्तु, अहं भानुवासरे नाटकं द्रक्ष्यामि. भवान्
वस्तूनि आनयतु आगमनसमये। अस्तु, अहम् आगमनसमये वस्तूनि आनेष्यामि। वयम् अग्रिमे पाठे मेलिष्यामः। नमो नमः।